परिवर्तितः निर्णयः। सिंहदेशे पूर्वं कश्चन वणिक् आसीत्। सः समुद्रवाणिज्येन प्रभूतं धनं सम्पादितवान् आसीत्। वार्धक्यं प्राप्य सः आसन्नमरणः यदा जातः तदा पुत्रं जयरामम् आहूय स्वस्य वाणिज्यादिव्यवहारस्य समग्रं विवरणम् उक्त्वा, वत्स, अहम् इव भवान् अपि समुद्रवाणिज्यम् एव करोतु, किन्तु कदापि वञ्चनापुरं तु मा गच्छतु इति बोधितवान्। पितुः मरणस्य अनन्तरं जयरामः चतस्रः महानौकाः स्वीकृत्य समुद्रवाणिज्यार्थं प्रस्थितवान्। वञ्चनापुरं गतं चेत् किं भवेत् इति परीक्षणीयम् इति जिज्ञासा उत्पन्ना जयरामस्य मनसि। स तु बुद्धिमान् आसीत्। यदि कोऽपि मां वञ्चयेत् तर्हि प्रतिवञ्चनं कर्तुम् अहं समर्थः अस्मि एव इति चिन्तयित्वा सः वञ्चनापुरं गतवान्। सूर्योदयसमये तेन वञ्चनापुरं प्राप्तम्। नौकाः समुद्रतीरे परित्यज्य सः धनुर्बाणादिकं गृहीत्वा मृगयार्थं प्रस्थितवान्। किञ्चित् दूरं यदा गतं तदा तेन कश्चन बकः दृष्टः। जयरामः बकं लक्ष्यीकृत्य बाणप्रयोगं कृतवान्। एकेन एव बाणप्रहारेण बकः मृतः। ततः अनतिदूरे एव मीनग्रहणे रतः कश्चन धीवरः एतत् दृष्ट्वा जयरामसमीपम् आगत्य, कः भवान्? मम पितरं मारितवान् खलु भवान्? भवतः एतं दुराचारं राजानं निवेदयिष्यामि इति उक्तवान्। किं बकः भवतः पिता? इति आश्चर्येण पृष्टवान् जयरामः। आम्, गतजन्मनि मम पिता आसीत् सः। एतस्मिन् जन्मनि बकरूपेण जन्म प्राप्य मीनग्रहणे मम साहाय्यं करोति स्म सः इति उक्तवान् सः धीवरः। एतत् श्रुतवतः जयरामस्य महान् कोपः आगतः। रे दुष्ट, गच्छतु तावत्। यं कमपि भवान् निवेदयति चेदपि न कापि हानिः मम इति कोपेन तम् उक्तवान् जयरामः। धीवरः प्रतिवचनं विना ततः निर्गतवान्। अनन्तरं जयरामः नगरं प्रविष्टवान्। नगरे मार्गे यदा सः गच्छन् आसीत् तदा कश्चन जनः तस्य अभिमुखम् आगत्य, चिरकालानन्तरं प्राप्तः खलु भवान्? पूर्वं कदाचित् मम दक्षिणकर्णं न्यासीकृत्य भवतः पितुः सकाशात् मया 10 रूप्यकाणि स्वीकृतानि आसन्। तत्ऋणं प्रत्यर्पयिष्यामि अद्य। मम दक्षिणकर्णं प्रत्यर्पयतु भवान् इति उक्तवान्। जयरामः आश्चर्यम् अनुभवन् तं जनं दृष्टवान्। तस्य वामकर्णमात्रम् आसीत्, दक्षिणकर्णः न आसीत्। कर्णन्यासविषयं मम पिता मां न उक्तवान् खलु इति तम् उक्तवान् जयरामः। तदर्थं मया किं करणीयम्? मम दक्षिणकर्णं प्रत्यर्पयतु, अन्यथा सर्वं राजानं निवेद्य भवन्तं दण्डयिष्यामि इति उक्त्वा सः ततः निर्गतवान्। जयरामः पुनः किञ्चित् अग्रे गतवान्। तदा काचित् तस्य समीपम् आगत्य, आये, 15 वर्षेभ्यः पूर्वम् एतं देशम् आगतः भवतः पिता मां परिणीतवान् आसीत्। इतः प्रतिगमनसमये माम् अत्रैव परित्यक्तुम् इच्छन् जीवननिर्वहणार्थं भवत्यै 10,000 रूप्यकाणि दास्यामि इति उक्तवान् आसीत् सः। तद्धनं भवता इदानीं दातव्यम्, अन्यथा एतं व्यवहारं महाराजं निवेदयिष्यामि इति धार्ष्ट्र्येण उक्तवती। जयरामः एतं दुष्टव्यवहारम् असहमानः, रे निर्गच्छतु इतः। भवत्यै एकां वराटिकाम् अपि न दास्यामि अहम् इति उक्त्वा स्वस्य नौकायाः समीपम् आगतवान्। तत्र नौकास्थाने कश्चन क्षौरिकः एतस्य दृष्टिगोचरः जातः। मुखक्षौरादिकं किमपि करणीयं वा श्रीमन्
इति पृष्टवान् सः क्षौरिकः। कियत् शुल्कम् इति पृष्टवान् जयरामः। भवता अहं सन्तोषितः चेत् तदेव शुल्कं मम इति उक्तवान् क्षौरिकः। जयरामः एतत् अङ्गीकृत्य मुखक्षौरं कारितवान्। शुल्करूपेण 1 रूप्यकं यदा दत्तं तदा क्षौरिकः तस्य स्वीकरणं निराकृतवान्। 5 रूप्यकाणि दत्तानि चेदपि तानि न स्वीकृतवान् क्षौरिकः। तदा जयरामः कोपेन भवते अहं किमपि न ददामि, भवान् यत् इच्छति तत् करोतु नाम इति उक्तवान्। ततः धीवरः, एककर्णः, महिला, क्षौरिकः च राजसभां गत्वा जयरामम् अधिकृत्य दोषारोपणं कृतवन्तः। जयरामः राजसभां प्रति आनायितः। विचारणा आरब्धा। आदौ धीवरः राजानम् उक्तवान्, महाराज, दिवङ्गतः मम पिता बकरूपेण जन्म प्राप्य मीनग्रहणे मम साहाय्यं कुर्वन् आसीत्। एषः तं मारयित्वा मम अपरिमितां हानिं जनितवान् अस्ति इति। राजा जयरामं दृष्ट्वा, यः अपराधः कृतः तदर्थं भवता एतस्मै धीवराय एका नौका दातव्या इति आदिष्टवान्। अनन्तरम् एककर्णः उत्थाय उक्तवान्, प्रभो, मम दक्षिणकर्णं न्यासीकृत्य अहम् एतस्य पितुः सकाशात् 10 रूप्यकाणि ऋणरूपेण प्राप्तवान् आसम्। इदानीम् अहं ऋणं प्रत्यर्पयितुं सिद्धः अस्मि, किन्तु एषः मदीयं दक्षिणकर्णं दातुं न सिद्धः। भवता एव न्यायान्यायं निर्णीय वक्तव्यम् इति। भवता तदीयः दक्षिणकर्णः दातव्यः, अन्यथा तस्मै एका नौका वा दातव्या इति जयरामम् उद्दिश्य उक्तवान् राजा। अनन्तरं सा महिला दोषारोपणं कृतवती। तस्यै अपि एका नौका दातव्या इति स्वकीयं निर्णयं श्रावितवान् राजा। अन्ते क्षौरिकः राजानम् उक्तवान्, मया क्षौरं कृतम्। प्रतिफलरूपेण एतेन अहं सन्तोषणीयः अस्मि। एषः आवयोः सन्धिः। एतेन एका नौका दत्ता चेदेव मम सन्तोषः भवति, न अन्यथा इति। क्षौरिकः यत् वदति तत् न्याय्यम् एव अस्ति। अतः भवता एतस्मै एका नौका दातव्या एव इति जयरामम् आदिष्टवान् राजा। राज्ञः न्यायनिर्णयक्रमं दृष्ट्वा जयरामः नितराम् आश्चर्यचकितः। एतस्य नगरस्य वञ्चनापुरम् इति नाम किमर्थम् आगतम् इति। अत्र गमनं मास्तु इति पिता किमर्थम् उक्तवान् आसीत् इति च जयरामेण इदानीम् अवगतम्। सम्पत्तिभूतानां चतुस्रूणां नौकानां दानम् आपतितम् आसीत्। इदानीम् एतस्मात् अपायात् मुक्तिं प्राप्तुं किं करणीयम् इति क्षणकालं चिन्तितवान् जयरामः। अत्रान्तरे अल्पवयस्कः राजकुमारः राजसभाम् आगतवान्। तदा जयरामः स्वकण्ठे स्थितं रत्नहारं राजकुमारस्य कण्ठे स्थापितवान्। राजा पुत्रं स्वसमीपम् आहूतवान्। राजकुमारस्य कण्ठे स्थितं रत्नहारं दृष्ट्वा सन्तोषं प्रकटितवान् सः। जयरामः सभासदः उद्दिश्य, भोः, मया राजकुमाराय कण्ठहारः दत्तः, यत् तत् दृष्ट्वा अपि सन्तोषम् अप्राप्तवान् अत्र कोऽपि अस्ति वा इति पृष्टवान्। वयं सर्वे सन्तुष्टाः स्मः इति उक्तवन्तः सभासदः। जयरामः क्षौरिकं पश्यन्, भोः, एतद्विषये कः अभिप्रायः भवतः? एतस्मात् भवान् अपि सन्तुष्टः अस्ति खलु इति पृष्टवान्। क्षौरिकः अनन्यगतिकया आम् इति उक्तवान्। तदा जयरामः महाराजम् उद्दिश्य, भवतः पुरतः एव अहं क्षौरिकं सन्तोषितवान् अस्मि। अतः एतस्मै मया नौका दातव्या नास्ति इति मम अभिप्रायः इति उक्तवान्। आम्, भवता एतस्मै नौका दातव्या नास्ति इति उक्तवान् राजा। अनन्तरं जयरामः महिलां पश्यन्,
अम्ब परिहारधनं दातव्यम् एव। अहं दातुं सिद्धः अस्मि अपि। किन्तु पत्न्या पत्युः कुलस्य आचारः पालनीयः एव। अस्माकं कुलस्य नियमः अस्ति यत् पत्युः मरणानन्तरं पत्नी चितां प्रविशेत् इति। दुरदृष्टवशात् वर्षात् पूर्वं मम पिता दिवङ्गतः अस्ति, अतः भवत्या चिता प्रवेष्टव्या। तदनन्तरं भवत्याः बान्धवेभ्यः धनं दास्यामि अहम् इति उक्तवान्। अहं कदापि चितारोहणं कर्तुं न सिद्धा इति उद्वेगमिश्रितस्वरेण उक्तवती महिला। तदा जयरामः राजानम् उद्दिश्य, महाराज, मत्कुलधर्मम् अपालितवत्यै एतस्यै मया नौका दातव्या नास्ति इति अहं भावयामि इति उक्तवान्। राजा भवदुक्तं युक्तम् इति उक्तवान्। अनन्तरं जयरामः एककर्णम् उद्दिश्य, भवतः कर्णस्य प्रत्यर्पणे मम आक्षेपः कोऽपि नास्ति। यदा मम पिता जीवति स्म तदा सहस्राधिकाः जनाः कर्णं न्यासीकृत्य धनं प्राप्तवन्तः आसन्। ते कर्णाः इदानीं मम देशे सन्ति। तेभ्यः भवतः कर्णस्य पृथक्करणं कष्टकरम्। अतः यदि भवान् स्वस्य वामकर्णं दद्यात् तर्हि तं नीत्वा साम्यं परिशील्य भवदीयं कर्णम् अन्विष्य उभयम् अपि प्रत्यर्पयिष्यामि। तावत्पर्यन्तं मम एकां नौकां भवदधीनं करिष्यामि। अतः आदौ भवान् स्वस्य वामकर्णं ददातु इति उक्तवान्। वामकर्णस्य दानं न अङ्गीकृतवान् एककर्णः। अतः राजा निर्णयं श्रावितवान् यत् एतस्मै एककर्णाय नौका दातव्या नास्ति इति। अनन्तरं जयरामः राजानम् उद्दिश्य, प्रभो, मम पिता मरणानन्तरं मीनजन्म प्राप्य नौकाचालेन मम साहाय्यं कुर्वन् आसीत्। तम्बकरूपी एतस्य पिता खादितवान्, अतः एव अहं बकं मारितवान्। मीनरूपी मम पिता यदि न स्यात् तर्हि अहं एतं द्वीपं न आगमिष्यामि एव इति उक्तवान्। एतत् श्रुत्वा राजा निर्णयं श्रावितवान् यत् धीवराय अपि जयरामेण नौका दातव्या नास्ति इति। अनन्तरं जयरामः सप्ताहं यावत् तस्मिन् देशे स्थित्वा राजातिथ्यं प्राप्य राजतः बहूनि उपायनानि अपि प्राप्य चतस्रुभिः नौकाभिः सह सन्तोषेण स्वदेशं प्रति गतवान्। कथा समाप्ता।